प्रणमामि स्वामी। ॐ शं वरुणः शन्नो देवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वाविंशतितमश्लोकतः उच्चारणं कुर्मः। उपेक्ष्य नामरूपे द्वे उपेक्ष्य नामरूपे द्वे उपेक्षणामरूपे दानन्दतत्परः सच्चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् समाधिं समाधिं सर्वदा सर्वदा कुर्यात् कुर्यात् हृदये वाथवा बहिः हृदये हृदयेऽथवा वाथवा बहिः बहिः सविकल्पो निर्विकल्पः सविकल्पो निर्विकल्पः समाधिर्द्विविधो हृदि समाधिर्द्विविधो समाधिर्द्विविधो हृदि दृश्यशब्दानुवेदेन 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 सविकल्पः पुनर्द्विधा विकल्पः सविकल्पः पुनर्द्विधा पुनर्द्विधा कामाद्याश्चित्तगादृश्याः कामाद्यश्चित्तवादस्यात् दृश्यात् साक्षित्वेन चेतनम् तत्साक्षित्वेन तत्त्वेन चेतनम् चेतनम् ध्यायेद्दृश्यानुविद्धोऽयम् ध्यायेदृश्यानुविद्धोऽयम् दृश्यानुविद्धेयम् समाधिः सविकल्पकः समाधिः समाधिस्य विकल्पकः विकल्पकः एवं ध्यानस्य अवस्थामिदानीं वदति।
केन प्रकारेण अस्माभिः ध्यानं करणीयम्। हृदगत अर्थात हृद्देशगत ध्यानं हृदये तथैव हृदयात् बहिः। एतदर्थमुक्तं हृदये अथवा बहिः। मूलतः तु समाधिः इत्युक्ते निर्विकल्पक अवस्था एव अस्ति। निर्विकल्पावस्था एव मूलतः समाधिः अस्ति। परं साक्षात् एषा अवस्था न प्राप्यते। अतः सविकल्पकत्वेन एव आरम्भः इत्युक्ते आदौ सविकल्पे एव प्रवेशः भवति। सविकल्पकं प्रति यदा वयं प्रयासं कुर्मः तदा एषः सविकल्पकसमाधिः अपि नेत्रे निमील्य यदा उपविशामः तदा बहुविध भावाः तत्र सन्ति। एकं तु ये भावाः इत्युक्ते वृत्तयः सर्वाः वृत्तिः तत्र अपसारयितुं दूरीकर्तुं प्रयत्नं कुर्मः। इत्युक्ते याः वृत्तयः सन्ति सर्वाः ताः दूरीकरणीयाः। दूरीकरणीयाः इत्युक्ते मनसि संकल्पाः न भवेयुः इति सामान्यः अर्थः। संकल्पः एव वृत्तिः इति। परन्तु एतत् सरलं तु नास्ति। वयं केवलं निर्णयं कुर्मः अनन्तरं मनसि संकल्पः न भविष्यति इति नास्ति। मनः तु चञ्चलमस्ति, निरन्तरं संकल्पयति। अतः तदर्थं प्रयासः कुत्रचित् बहिः करणीयः भवति। बहिः इत्युक्ते मनः यत्र विषयेषु रमते गच्छति तत्रैव अस्माभिः कटिंग करणीयं भवति। तत्र कर्तरी चालनीया। तादृशविषयाः न्यूनाः यथा भवेयुः इति एकम्। द्वितीयं किमस्ति? एते ये विषयाः सन्ति तेषु विषयेषु वास्तविकतायाः दर्शनम्। यदा वास्तविकतायाः दर्शनं कुर्मः तर्हि दृश्यमानाः विषयाः सर्वेपि तस्य कश्चन आकारः, किंचन रूपं, किंचन नाम, आकारः इत्युक्ते सामान्यः स्थूल पदार्थः अस्ति तर्हि तस्य लम्बाकारः दीर्घता वा लम्बाई वा लम्बता अथवा लम्बाई वा इत्युक्ते लम्बता वा उत कोणाकारः चतुष्कोणाः इत्यादयः द्विकोणः त्रिकोणः चतुष्कोणः षट्कोणः एवमिति स्थूलतायाः। यदि सूक्ष्मतां पश्यामः तर्हि माधुर्यम् आम्लम् इत्यादि। ततोपि सूक्ष्मं पश्यामः तर्हि आनन्दरूपेण अस्ति। आनन्दरूपेण इत्युक्ते मनसि काचित् एका
सुखरूपा आनन्दरूपा वृत्तिः भवति। एवं एते सर्वे विषयाः एतेन आकारेण भवन्ति। स्थूलतया आकारः, पुनः तेषां विषयाणां रसादिरूपेण आकारः, ते इत्युक्ते अस्माकं समीपे तेषां स्वरूपस्पष्टता भवति। एवं चेत अन्ततो गत्वा श्रूयते वा? न श्रूयते स्वामीजी। न श्रूयते। कृपया पुनः एकवारं वदतु। न इदानीं श्रूयते खलु? आम्। एवं एते ये विषयाः सन्ति ते विषयाः वस्तुतः विचारेण समीक्षा द्वारा स्पष्टाः भवन्ति। एतेषां विषयाणां मूलं तु मूलकारणम् इत्युक्ते यत्र एतेषां विषयाणां प्रतीतिः अस्ति तत्तु आत्मचैतन्यमेव, परमात्मचैतन्यं ब्रह्म एव इति। अतः किं करणीयं? तेषु सर्वेषु विषयेषु मूलं यदस्ति परमात्मा तद्द्रष्टव्यम्। अतः निरन्तरं प्रतिवस्तु यदा मूलं परमात्मा अस्माभिः अवलोक्यते, दृश्यते, तदा तस्मिन् परमात्मनि एव अस्माकं निरन्तरं भावः भवति। तदा सः भावः, सा वृत्ति ब्रह्माकारा वृत्ति इति उच्यते, ब्रह्मात्मभावः इति उच्यते। एषा एव वृत्तिः, एषा वृत्तिः इदानीं साकारा अस्ति, ब्रह्माकाराकारिता अस्ति। अतः सगुणवृत्तिः अस्ति। वृत्तिः तु सगुणात्मिका एव भवति। अतः सगुणध्यानमिति। पुनः इतः एव आत्मस्वरूपं प्रति निरन्तरं चिन्तनेन वयं यदा अस्माकं एषा वृत्ति तस्मिन् तदात्मस्वरूपे लयं प्राप्नोति, तदा वृत्तिः वृत्तिरूपेण न तिष्ठति, अपितु अभिभूता भवति। यथा रात्रौ प्रज्वालितः दीपः प्रातः यद्यपि दीपः अस्ति, ज्वलति, प्रकाशते, परन्तु रात्रौ यः दीपः यादृक्रूपेण दृश्यते स्म, सः दीपः दिने तादृक्रूपेण यद्यपि विद्यते परन्तु न दृश्यते। अतः तस्य दीपस्य इत्युक्ते दीपप्रकाशस्य अभिभूतता भवति सूर्यप्रकाशे, महाप्रकाशे। अयं प्रकाशः लयं प्राप्नोति। एवमेव ब्रह्माकारवृत्तिः अन्ततो गत्वा एषा या परमात्मा इत्युक्ते एषः यः परमात्मा, एतद्यत् परमात्मतत्त्वमस्ति तस्मिन् तत्त्वे लयं प्राप्नोति। तदा अहम् इति चिन्तनं यदासीत् तत् केवलं ब्रह्ममात्रमेव तत्र तिष्ठति। अहं वृत्तिः तत्र न भवति, तदा ब्रह्म एव। अतः ब्रह्मैव अहमस्मि,
ब्रह्म एव अहमस्मि, ब्रह्म एव अहमस्मि। तदा अहमस्मि इत्युक्ते अहमस्मि इति चिन्तयितुं तत्र नास्त्येव। तदा ब्रह्म एव, ब्रह्म मात्रमेव। एषा एव स्थितिः अस्ति समाधि स्थितिः। एतां स्थितिं प्राप्तुं तत्र द्विधा वृत्तीनां कथनं भवति। आन्तरदेशे बाह्यदेशे इति विभागं कृत्वा वृत्तिः अस्ति। तत्र तेषु दृश्य शब्दानुविद्ध सविकल्पक समाधिः इति उक्तः। अनन्तरं वृत्तयः काः इति तदपि निर्दिष्टं। कामाद्याः चित्तगाः दृश्याः इत्युक्ते कामादि विषयाः ये सन्ति अंतःकरणे मनसि बुद्धौ बहवः विषयाः सन्ति। ते मनसः बुद्धेः अंतःकरणस्य धर्माः। यथा इच्छा, रागः, द्वेषः, क्रोधः, लज्जा, भयः, एताः सर्वाः वृत्तयः सन्ति, अंतःकरणस्य धर्माः। एतासु वृत्तिषु एव सर्वविषयाणाम् आवेशः भवति। कामादिषु विषयाणां प्राप्ति तदर्थं प्रयासः, तस्य प्राप्ति भवति। प्रयासः इत्युक्ते साधनानाम् एकत्रीकरणं, साधनैः पुनः तत्र इत्युक्ते साधनानि उपयुज्य कर्मद्वारा विषयप्राप्तिः। विषयप्राप्तिसमये मनसि कश्चन आमोदः, पुनः तस्य विषयस्य सेवनं। तेन सेवनेन मनसि सुखात्मिका वृत्ति, दुःखात्मिका वृत्ति, काचित् एका वृत्ति उत्पद्यते। यदि वृत्तिः सम्यक् अस्ति, रोचते, तदर्थं पुनः प्रयासः। वृत्तिः सम्यक् नास्ति, न रोचते, दुःखरूपा अस्ति, ततः पुनः पलायनम्। एवं एकैकां वृत्तिमधिकृत्य, यथा काममधिकृत्य एवं तथैव अन्याः याः वृत्तयः सन्ति ताः अधिकृत्यपि एवमेव व्यवहारः भवति। अर्थात् एताः सर्वाः याः वृत्तयः सन्ति ताः वृत्तयः कथं सन्ति? आगच्छन्ति, गच्छन्ति, भिन्न भिन्न रूपेण तत्र व्यवहारस्य कारणमस्ति। अतः दृश्यत्वेन इत्युक्ते यदि वृत्तिः प्राप्तिरूपविषयः अस्ति तर्हि तत्प्राप्तये अहं कर्ता भवामि। तदा सः विषयः मम कृते कर्म भवति। तदर्थं क्रिया येन सम्पाद्यते। अयमेव विषयः। यदा अहं कर्ता इति कर्तृत्वभावः आगच्छति। विषयः प्राप्तः इति विषयं प्राप्य भुज्यते, तस्मात् भोक्तृत्वभावः आगच्छति। एते सर्वेपि भावाः ये सन्ति ते भावाः एतावता अस्माभिः चिन्तितं वास्तविकतया मयि न सन्ति एव। इत्युक्ते आत्मा स्वयं स्वरूपतः तो अकर्ता अस्ति, अभोक्ता अस्ति। अतः कर्तृत्वं भोक्तृत्वं यदस्ति तत्सर्वं कुत्र अस्ति? अनात्मनि अस्ति। अनात्मा स्वयं जडः अस्ति, कर्तुं न शक्नोति। कुतः? अनात्मनि एवं कर्तृत्वं भोक्तृत्वं विचारद्वारा ज्ञायते। मायाशक्त्या, मायाशक्तिः पुनः का? ईश्वरस्य शक्ति एव माया अस्ति। एवं विविध रूपेण विचारं कृत्वा अस्माभिः किं प्राप्तं? गुणेषु वर्तन्ते इति। अतः ततः एव एतत् सर्वम्। इत्युक्ते यदि एते सर्वे विषयाः सन्ति तर्हि ते विषयाः, तान् विषयान् अहं पश्यामि। पश्यामि इत्युक्ते अनुभवामि। तत्सर्वं पश्यामि इति कथनेन अनुभवः इत्यादिकं सर्वं तत्र समाविष्टं भवति। तस्य बोधः, ज्ञानम्।
एवं चेत अहम यदपि अनुभवामि यदपि पश्यामि तस्य विषयस्य अनुभवकर्ता यदि अहम अस्मि तर्हि सः विषयः मम कृते दृश्यं भवति, अहम द्रष्टा भवामि। एवं चेत एते सर्वे चित्तगाः कामाद्याः सर्वे विषयाः दृश्याः सन्ति। एतान् विषयान् कः पश्यति? चेतनः। अतः साक्षित्वेन चेतनम्। एवं प्रकारेण यदा ध्यानं क्रियते सर्वेपि विषयाः दृश्याः। तत्र एकं लघुसूत्रं यदि स्मर्यते, किं लघुसूत्रं तत्? यद्दृश्यं तज्जडं, यज्जडं तन्मिथ्या। एवं दृष्टं चेत यावद् यावद् दृश्य रूपेण तावत् सर्वं मिथ्या एव। एतत् एकं यज्जडं तद्दृश्यं यद्दृश्यं तद्मिथ्या, एतत् एकेन वाक्येन यदा उच्यते तदा एतस्य पृष्ठतः अस्माभिः प्रक्रियया ज्ञातमस्ति किं किं दृश्यमस्ति, किमर्थं तज्जडमिति उच्यते, यज्जडमस्ति तद् मिथ्या किमर्थमिति उच्यते। तत् पठितं ज्ञातं श्रुतम् अस्माभिः आलोडितम्। अतः एकमेव वाक्यं तत्र स्मरणीयम्। यद्यद् दृश्यते चक्षुभ्याम्, यही यद्यद् चक्षुभ्यां दृश्यते इत्युक्ते इंद्रियं, तत्सर्वं मिथ्येति भावयेत्। अतः एकम् इंद्रियम् उद्दिश्य सर्वाणि इंद्रियाणि अस्माभिः तत्र अवगन्तव्यानि। एवं दृश्यम् इति तस्य अहं द्रष्टा। अतः दृश्याणां परिवर्तनम् अस्ति। द्रष्टा तु अहमेव एकः एव। एवं प्रकारेण निरन्तरं यदा ध्यानं करोति तदा तस्य ध्यानस्य नाम किमुच्यते? दृश्यानुविद्ध सविकल्पक समाधिः। दृश्यानुविद्ध सविकल्पक समाधि कस्मिन् देशे? हृदि। सविकल्पकः निर्विकल्पकः समाधि द्विविधा हृदि इति उच्यते। तत्र पुनः दृश्य शब्दानुवेदेन सविकल्पकः। अतः एषः यः समाधिः अस्ति, एषः समाधिः हृदय देशे इति पश्यामः चेत् एतस्य समाधेः नाम किम् अभवत्? हृद्देशे दृश्यानुविद्ध सविकल्पक समाधिः। स्पष्टम्? हृद्देशे हृदय देशे दृश्यानुविद्ध सविकल्पक समाधिः। अत्र किं कर्तुमुच्यते? कामादि हृद्देशे हृदये इत्युक्ते अन्तः। बहिः ये विषयाः सन्ति तेषां चर्चा अत्र नास्ति, तदनन्तरं क्रियते। अन्तः ये विषयाः सन्ति ते सर्वेपि विषयाः अस्माकं कृते दृश्याः एव, दृश्यकोटौ। तेषां सर्वेषाम् अहं साक्षी अस्मि। अतः नेत्रे निमील्य मनसि या कापि वृत्ति आगच्छति सर्वं दृश्यम्। अहं साक्षी। दृश्यं परिवर्त्यते, यत्किमपि परिवर्त्यते तत् न सत्यम्, यत् न परिवर्त्यते तत् सत्यम्। अहमेव अपरिवर्तनशीलः, अन्यत् सर्वं परिवर्तनशीलम् इति विचारः क्रियते चेत् विचारेण शनैः शनैः दृश्याः अपि समाप्तिं गमिष्यन्ति इति प्रक्रिया अस्ति। एतदुक्त्वा अनन्तरं पुनः अग्रे द्वितीयः समाधि
हृद्देशे एव द्वितीयः समाधिः कः इति अत्र निर्दिश्यते। श्लोकं पश्यामः। असंगाः सच्चिदानन्दः असङ्गः असङ्गः सच्चिदानन्दः संगः सच्चिदानन्दः असङ्गः सच्चिदानन्दः स्वप्रभोद्वैतवर्जितः स्वप्रभोद्वैतवर्जितः अस्मीति शब्दविद्धोऽयम् अस्मीति शब्दविद्धोऽयम् समाधिः सविकल्पकः समाधिः सविकल्पकः असङ्गः सच्चिदानन्दः स्वप्रभोद्वैतवर्जितः अस्मीति शब्दविद्धोऽयम् समाधिः सविकल्पकः असंगः सच्चिदानन्दः स्वप्रभः द्वैतवर्जितः अस्मि इति अयं सविकल्पक इति अयं शब्दविद्धः सविकल्पकः समाधिः। अन्वयः अपि तथैव साक्षात् अस्ति। यतो हि अस्मि इति क्रियापदेन कर्ता कः भवति? अहम्। अस्मि इति क्रियापदेन कर्ता कः? अहम् अस्मि। अहम् इत्यस्यैव विशेषणानि सन्ति। असंगः, अहम् असंगः अस्मि, अहं सच्चिदानन्दः अस्मि, स्वप्रभः अस्मि, अहं द्वैतवर्जितः अस्मि इति केचन शब्दाः निर्दिष्टाः। अन्ये बहवः शब्दाः एवमेव आत्मनः विशेषणत्वेन उपयुज्यन्ते। तान् सर्वान् शब्दान् अत्र वयम् अवगच्छामः। उपलक्षणरूपेण श्लोके कतिचन शब्दाः दत्ताः। एवम् अहमस्मि इत्युक्ते यदा विषयाः अस्माभिः चिन्तिताः ते सर्वेपि विषयाः दृश्याः सन्ति। तान् विषयान् यः पश्यति सः द्रष्टा अस्ति, साक्षी अस्ति। साक्षित्वेन कः अस्ति इति? चेतनः अस्ति इति उक्तम्। साक्षित्वेन चेतनः अस्ति इति उक्तं चेत् अत्र विषयान् सर्वान् अहमेव पश्यन्नस्मि। यदि विषयान् सर्वान् अहमेव पश्यन्नस्मि तर्हि चेतनः इति पदस्य अर्थः अर्थात् पदार्थः इत्युक्ते अहमेव अस्मि इति। अतः यतो हि विषयान् अहं पश्यामि अतः अहमेव साक्षी इति। यदा अहमेव साक्षी इति तर्हि चेतनः चैतन्यं स्वरूपतः कथमस्ति? चैतन्यं स्वरूपतः असंगः अस्ति। इत्युक्ते विषयाणां संगः चैतन्येन सह न भवत्येव। विषयाणां संगः न भवति। यथा आकाशः अस्ति, आकाशः कथमस्ति? असंगः अस्ति। एतस्मिन् आकाशे सर्वविध वस्तूनि सन्ति, सर्वाः क्रियाः सन्ति, सर्वेपि व्यवहाराः सन्ति। यद् वस्तु यादृशमस्ति तस्य प्रभावः तस्मिन् वस्तुनि एव। तद् वस्तु आकाशे अस्ति अतः आकाशे अपि प्रभावः भवेत् वा? न भवति।
इदानीं होलिकोत्सवः आसीत्। होलिकोत्सवस्य होलिकायाः दहनानन्तरम् अपरेद्युः रङ्गोत्सवः आसीत्, वर्णोत्सवः। वर्णैः सर्वे क्रीडितवन्तः। सर्वे यदा क्रीडां कुर्वन्ति स्म तदा सर्वेषां मुखं देहः भिन्न भिन्न वर्णयुक्तः जातः। यत्र स्थित्वा क्रीडितवन्तः तत्र भूमिः अपि वर्णमयी जाता। परम् आकाशे कश्चन वर्णः अभवत् वा? कदाचित् उड्डयनसमये किञ्चित् कालम् आकाशे अपि वर्णः दृश्यते स्म। यदि आकाशस्य तेन वर्णेन सह संगः जायते भवति तर्हि यथा पृथ्वी वर्णमयी दृश्यते, वस्त्रं वर्णमयं दृश्यते, मुखं वर्णमयं दृश्यते, तथैव आकाशः अपि निरन्तरं वर्णमयं भवेत्। अस्माकं मुखं प्रक्षालयामः वर्णः गमिष्यति। पृथिव्याः वर्णः कदा गमिष्यति? यदा प्रक्षालनं भवतु, वृष्टिः भवतु, अथवा जनाः गमनागमनेन स्वपादाभ्यां नयन्ति किञ्चित् किञ्चित्, समाप्तं भवति। अथवा कश्चन स्वच्छं कुर्यात्। आकाशे सा क्रिया कुत्र क्रियते? इत्युक्ते आकाशस्य संगः वर्णेन सह न आसीत् एव। एतस्मात् किमुच्यते? असंगः इति। यदि संगः इति भवेत् तर्हि घटे विद्यमानः आकाशः घटं स्वीकृत्य यदा वयं गच्छामः तर्हि तस्मिन् घटे आकाशः अपि गच्छेत्। यतोहि संगः अस्ति अतः परिच्छिन्नता भविष्यति। परन्तु आकाशः तु न तथा परिच्छिन्नः भवति। घटेन सह आकाशः गच्छति चेत् घटस्य स्थाने आकाशः एव न भवति। तथा नास्ति। एवमेव परमात्म चैतन्यमपि असंगः एव अस्ति। यदि एतेषां विषयाणां संगः एव न भवति तर्हि भयं कुतः आगच्छति? व्याघ्रः अस्ति, व्याघ्रं दृष्ट्वा भयम् अनुभवामः। सर्पः अस्ति, सर्पं दृष्ट्वा भयम् अनुभवामः। अथवा साक्षात् मृत्युः भवेत् इति विचिन्त्य भयम् अनुभवामः। यदा भयम् अनुभवामः तदा संगता प्राप्यते इति वक्तव्यं भवति। यदि संगता न प्राप्यते तदा भयस्य किमपि कारणं न संभवति। संगता प्राप्यते इत्युक्ते तादात्म्यम् अस्ति। तस्मिन् तादात्म्यं भवति। यदा तादात्म्यं भवति तदा तस्य प्रभावः भवति। तदा तेषां धर्माः गुणधर्माः सर्वे प्राप्यन्ते। वस्तुतः आत्मनः संगः एव नास्ति। वस्तुतः आत्मनः संगः एव नास्ति इत्युक्ते तथापि यदि अनुभूयते, वस्तुतः आत्मनः संगः नास्ति तथापि यदि एतत् सर्वम् अनुभूयते, यथा भयादिकम्, एतत् सर्वं भयादिकम् इति उक्तं चेत् सुखं दुःखं तदपि सर्वं परिगणनीयम्। एतत् सर्वं यदि अनुभूयते तर्हि वस्तुतः नास्ति चेत्, अनुभूयते चेत् अवस्तुतः अस्ति, अर्थात् अवास्तविकम् अस्ति। यदि अवास्तविकम् अस्ति तर्हि तदर्थं केवलं ज्ञानम् आवश्यकम् अस्ति।
बोधः आवश्यकः अस्ति। एतत् न वास्तविकम्। गृहे कण्डोले पंचविध फलानि स्थापितानि सन्ति। तत् स्वीकृत्य खादितुं गच्छति। यदा स्वीकरोति तस्य भारं दृष्ट्वा एव गम्यते, अरे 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 एवं तु फलं न भवति, अत्र तु भारः एव नास्ति। अनन्तरं दृष्टं चेत् किम् अनुभूतम्? एतत्तु कृत्रिमम् अस्ति। बालाः कदाचित् मेलां गच्छन्ति, ततः क्रीडनकं सर्वम् आनयन्ति। तेषु कदाचित् सर्पः, व्याघ्रः एतत् सर्वमपि लभ्यते, तदपि आनयन्ति। अनन्तरम् आनीय बालाः सन्ति, गृहमागत्य गृहे क्रीडन्ति। तदा किं चिन्तयन्ति? मातरं भाययामः इति। शीघ्रं माता एव भवति, साक्षात् तु मातरं भाययामः। भाययामः इत्युक्ते वयं कारयामः। अतः किं करोति? तत्र मन्दं गत्वा सर्पः एकं क्रीडनकमेव, सर्पम् आनीतवान् अस्ति। सर्पं मातुः अङ्के स्थापयति। अनुक्षणं माता सर्वं त्यक्त्वा ततः उत्तिष्ठति। बालः तेन सह अन्ये सर्वे जानन्ति स्म, तेषाम् आनन्दः भवति, सर्वे हसन्ति। किम्? अनन्तरं यदा माता अपि अवगच्छति किमस्ति एतत्, अर्थात् प्लास्टिक् सर्पः अस्ति इति यदा अवबुध्यते, अनन्तरं पुनः तेन सर्पेण भीतिः भवति? न भवति। इत्युक्ते भयमासीत्, तत्र सर्पः वास्तविकः इति बुद्धिः आसीत्। तस्मिन् क्रीडनके सत्यत्व बुद्धिः आसीत्। अन्ततो गत्वा यदा बोधः अभवत्, सर्पः अवास्तविकः न वास्तविकः, अनन्तरं भयं नास्ति। एवमेव यदा अस्माकं स्वरूपबोधः भवति, तदा जगति एतेभ्यः सर्वेभ्यः विषयेभ्यः एषा स्थितिः न आगच्छति। आहत्य एषः तु बोधनविषयः अस्ति। एतावत् यदा अवबुद्धं यत् अहम् इत्युक्ते, यदा उक्तं साक्षित्वेन चेतनं, तर्हि चेतनम् इत्युक्ते ब्रह्म। चेतनम् इत्युक्ते ब्रह्म एव। यदा चेतनम् इति उच्यते तदा चेतनम् इत्युक्ते आत्मा। आत्मा इत्युक्ते अहमेव। अतः चेतनम् इत्युक्ते अहमेव, तर्हि अहं चेतनः एव। एवं चेत् अहमेव साक्षी, चेतनः एव साक्षी। आत्मनः ब्रह्म चैतन्यस्य स्वरूपं किमस्ति? स्वरूपतः तु असङ्गः अस्ति। अतः अहम् असङ्गः इति बोधः। इदानीं ध्यानावस्थायाम् असङ्गः इति स्मरणस्य आवश्यकता कदा भवति? यदा वयं नेत्रे निमील्य उपविशामः, तदा किं? दृग्दृश्य विवेकस्य पुस्तकम् उद्घाट्य 25तमः श्लोकः तत्र पुरतः स्थापनीयः। असङ्गः इति शब्दः द्रष्टव्यः, अतः असङ्गः इति वक्तव्यं। तत् नास्ति। असङ्गः इति पदस्य शब्दः कुत्र द्रष्टव्यः? नेत्रे निमील्य यदा उपविशामः तदा बहवः भावाः आगच्छन्ति। इत्युक्ते चित्ते बहवः विषयाः स्थिताः सन्ति। एतादृशविषयाः यदा आगच्छन्ति तदा, अथवा नेत्रे निमील्य यदा उपविशामः तदा गृहे स्मः, गृहे कस्यचित् बालस्य रोदनध्वनिः आगच्छति। पाकशालातः कश्चन शब्दः भवति। बहुवारम् उच्यते खलु, माता जपं करोति, वधू
क्षीरं स्थापितवती अस्ति उष्णं कर्तुम्, अनन्तरं तस्याः ध्यानम् अस्ति, वधू पश्यन्ती अस्ति, तथापि माता किं वदति, क्षणं स्थित्वा तत्र दृष्टि गच्छति, अनन्तरं वदति अरे क्षीरं पश्यतु, क्षीरं पश्यतु, न चेत् बहिरागच्छेत्, क्षीरं पश्यतु इत्युक्ते तस्याः मतिः कुत्र अस्ति, क्षीरं न पतेत्, उष्णीकर्तुं स्थापितमस्ति, क्वथितं भविष्यति, बहिरागमिष्यति। एतादृश कति विषयाः, क्षीरम् अस्ति चेत् क्षीरम्, अन्यत् नास्ति चेत् अन्यः विषयः, एतादृश कति विषयाः सन्ति। तान् विषयान् तस्मिन् समये यदा जपं कुर्वती अस्ति तदा जपमात्रम् एव करणीयं, परन्तु तस्मिन् विषये कति विषयाः, एतत्तु जपसमये अस्ति। नेत्रे निमील्य ध्यानं कुर्मः चेत् का स्थितिः भवति, यतोहि तत्र तु अधिकसूक्ष्मता अस्ति, तस्मिन् समये तु इतोपि अधिकं सर्वम् आगमिष्यति। यदा एते विषयाः मनसि आगच्छन्ति तदा अस्माभिः किं वक्तव्यम्, असङ्गोऽहम्, असङ्गोऽहम्, एतैः सर्वैः विषयैः सह मम सङ्गः एव नास्ति, एतत्तु बहिः सर्वम् एवमेव जायमानमस्ति, यथा बहिः जायमानमस्ति अन्तः अपि इन्द्रियेषु मनस्सु बुद्धिषु देहे जायमानमस्ति, तदपि तत्र निरन्तरं चिन्तनीयं भवति, असङ्गोऽहम्। अतः अहम् असङ्गः इति यदा चिन्तयति, नेत्रे निमील्य उपविष्टः इत्युक्ते एषा अपि तस्य समाधिरेव उच्यते, सम्यक् आधीयते अस्मिन् ब्रह्मात्म चैतन्ये इति, इत्युक्ते अहं ब्रह्म एव इति तत्र स्वात्मानं स्थापयित्वा तिष्ठति, परन्तु अन्यत् किमपि यदि आगच्छति विचारः दृश्यः विषयः तदा तत्सर्वं निराकरोति, अतः असङ्गः। पुनः मनसि अन्येऽपि भावाः आगच्छेयुः खलु, इत्युक्ते ह्यः सायं कश्चन समाचारः प्राप्तः, सखी दिवंगता इति। इदानीं सखी दिवंगता इति समाचारः प्राप्तः, रात्रौ अपि सम्यक् निद्रा नासीत्, मनसि तदेव प्रचलति, अस्माकं सर्वेषाम् अनुभवः स्यात् इति एकं दृष्टान्तं वदामि। तदा प्रातः ध्यानसमये किं करोति, नेत्रे निमील्य उपविशति, आरात्रि यत् चिन्तनम् आसीत् पुनः प्रातः तदेव तिष्ठति, तद् न समाप्तम्, अतः पुनः सः एव विचारः आगच्छति, किं भवति, सा दिवंगता अथवा सः दिवंगतः, समानवयस्कः वयस्का वा, मत्तः एकवर्षम् एव ज्येष्ठा वा ज्येष्ठः, इत्युक्ते अहमपि एवमेव मरणं प्राप्स्यामि, एवमेव मरणं प्राप्स्यामि इति चिन्तयति, ममापि मरणं भविष्यति। इदानीम् एते विषयाः आगताः किल, कामाद्याः एव विषयाः सन्ति आदिपदेन, तदानीं किं चिन्तनीयं, वस्तुतः अहं तु सत्स्वरूपः, सत्स्वरूपः अस्मि इत्युक्ते, सत् इत्युक्ते त्रिषु कालेषु यत् तिष्ठति तत् सत्, अतः त्रिषु कालेषु किं तिष्ठति, ब्रह्म परमात्मा चैतन्यमेव। देहानाम् आवागमनं भवति, परन्तु यः देही अस्ति तस्य मरणं तु न भवति। देही इत्युक्ते सूक्ष्म देहे अहंकार प्राप्तः इति देहः जीवः, परन्तु सूक्ष्म देहे तादात्म्य रूपेण यः आभासः अस्ति तस्यापि मूलं भासः बिम्बः, तदहमस्मि चेतनः इति स्मर्यते तस्मिन् समये चेत् अहं सत्स्वरूपः अस्मि, अतः सत्स्वरूपोऽहम्।
अजोऽहम् मम जन्म नास्ति मम मरणमपि न भविष्यति यस्य जन्म तस्य मरणं सत्स्वरूपः अहमस्मि इति। अनन्तरं कदाचित् विषयः आगच्छति, अरे एतदहं न जानामि, एतदेवमस्ति, अहं किमर्थं न अवगतवती, अन्ये सर्वे अवगतवन्तः, अहं किमर्थं न ज्ञातवान्, बालः जानाति, अन्ये ज्ञातवन्तः, किमर्थम्, अर्थात् अज्ञानता प्रविष्टा। अथवा तद्विपरीतम्, अहं सर्वं जानामि, एते सर्वे किमपि न जानन्ति, वारं वारं वदामि तथा न करोतु, तथापि एते एवमेव कुर्वन्तः भवन्ति। एतत् सर्वं नेत्रे निमील्य विचारः आगच्छति। यदा एषः विचारः आगच्छति तदा वस्तुतः अहं साक्षी चेतनः ज्ञानस्वरूपः इत्युक्ते सर्ववृत्तीनां यः बोधः अस्ति तेषाम् अपि अहं साक्षी, अहं स्वरूपतः ज्ञानस्वरूपः अस्मि, मयि ज्ञानस्य अपूर्णता नास्ति, अतः सर्वज्ञः परमात्मा इति उच्यते। आत्मा ब्रह्म चैतन्यं सर्वज्ञः अस्ति, सर्वज्ञता एव चित्रूपेण उच्यते। अतः चित्स्वरूपोऽहं। यदा यदा ज्ञान विषयः आगच्छति तदा तस्य विषयस्य अपि निराकरणं करणीयम्। अहं चित्स्वरूपः अस्मि, चित्स्वरूपोऽहम्। मनसि दुःखं भवति, यदा दुःखं प्रविशति अथवा सुखं प्रविशति, सुख दुःखम् अपि तेन सह अपि मम संगः नास्ति। अहं कीदृशः अस्मि, सुखस्वरूपः अस्मि, आनन्दस्वरूपः अस्मि, अतः आनन्दस्वरूपोऽहम्। अहम् आनन्दस्वरूपः अस्मि। निरन्तरं विपरीत वृत्तीनाम् अपसारणम् इत्युक्ते यत्र आनंद अल्पता अथवा आनंद प्राप्ति आनंदस्य अपूर्णता, ज्ञान अल्पता ज्ञानस्य प्राप्ति ज्ञानस्य अपूर्णता, अहम् इति एतस्मिन् विषये यदा संदेहः अथवा विषयः आगच्छति, जन्म प्राप्य मरणं, जन्म प्राप्तिः मरणम् इत्यादिकम् एते विषयाः आगच्छन्ति। एतान् विषयान् स्वीकृत्य यदा यदा एतादृशः विषयः आगच्छति तदा तदा किं करणीयं, सच्चिदानन्दस्वरूपोऽहम्। सर्वे विषयाः गताः, अहं स्वरूपतः एवमस्मि। स्वप्रभः, स्वप्रभः इत्युक्ते स्वयं प्रकाशमानः। स्वयं प्रकाशमानः इत्युक्ते अहम् अस्मि इति यावत् कालपर्यन्तं स्वामीजी न वदिष्यति तावत् कालपर्यन्तं मम विश्वासः नास्ति। एवं भवताम् अस्ति? अहम् अस्मि इति स्वामीजी आगत्य वदिष्यति भवान् जीवति, तदा अहम् उत्थास्यामि, अहं जीवामि, अन्यथा अहं मृतः। चिन्तयति कोऽपि? कस्यामपि स्थितौ अहं मम कृते अज्ञातः नास्मि। अज्ञानस्य तत्र देहम् अधिकृत्य तादात्म्यम् अधिकृत्य अज्ञानं निश्चयेन प्रवर्तते। अहमिति मूलभूततया स्वरूपं न जानामि, परन्तु देहम् अधिकृत्य मम अमुक नाम, अमुक कुलम्, अमुक गोत्रम्, अमुक माता पिता इत्यादि तत्सम्बद्धम् एवं स जानाति, परन्तु तत्रापि अहम् इति अंशं तु जानाति एव। तत्रापि तस्य स्वस्य ज्ञानं नास्ति इति नास्ति, स्वस्य मूलभूत स्वरूप बोधः नास्ति इति भवति। परन्तु शास्त्रोपदेशेन तदपि अस्माभिः यदा अवगम्यते तदानीं तदपि तथा नास्ति। इत्युक्ते अहम् इति स्वरूपतः स्वरूपबोधः अस्ति। स्वरूपबोधः इत्युक्ते अहम् इति ज्ञातुं मम कृते अन्यस्य कस्यापि साहाय्यस्य
अपेक्षा नास्ति। अर्थात दीपस्य प्रज्वलितः दीपः अस्ति तस्य दीपस्य दीपान्तरापेक्षा न भवति, परन्तु अप्रज्वलितः दीपः चेत् दीपान्तरापेक्षा भवति। अन्य दीपः यथा मैच बॉक्स आवश्यकं भवति प्रज्वालयितुं, परन्तु यः दीपः प्रज्वलितः अस्ति तस्य कृते मैच बॉक्स वा अन्यत् किमपि आवश्यकं भवति न भवति। निरन्तरं प्रज्वलितस्य कृते न भवति। अहं तथा अस्मि स्वरूपतः, तावदेव न, अन्यान् प्रकाशयामि। स्वप्रभः सन् इत्युक्ते मम ज्ञानार्थं, मम स्वरूपबोधार्थं, अथवा मम एतद् यद् स्वरूपमस्ति तस्य कृते अन्यस्य प्रमाणस्य आवश्यकता नास्ति, परन्तु अन्यान् विषयान् अहमेव प्रमाणीकरोमि। पुरतः विद्यमानः विषयः अस्ति, तस्य विषयस्य प्रमाणम् अहं करिष्यामि। यथा निर्दिष्टम् अयं माला इति, इयं माला इति, इयं माला इति यदा निर्दिश्यते तदा नेत्रयोः व्यापारः भवति मालापर्यन्तं। नेत्रम् इत्युक्ते नेत्रमाध्यमेन अन्तःकरणस्य वृत्ति बहिरागत्य मालापर्यन्तं गच्छति, मालादेशं व्याप्नोति, अनन्तरम् इयं माला इति प्रमाणयति। एवं माला अस्ति इति माला स्वयं प्रमाणयितुं न शक्यते। माला अस्ति इति एतस्य प्रमाणम् इत्युक्ते एतस्य सिद्धता, सिद्धिः अहमेव, सिद्धिम् अहमेव करोमि। अतः अहं स्वप्रकाशरूपः सन् सर्वान् प्रकाशयामि। सर्वमपि यत्किमपि ज्ञानं बोधः भवति तस्य बोधस्य कारणं मूलं तु अहमेव, यतोहि अहं तु बोधस्वरूपः स्वप्रकाशरूपः अस्मि। मम प्रकाशनाय अन्यस्य कस्यापि आवश्यकता नास्ति। अतः इदानीम् अहं ब्रह्म अस्मि इति एतदर्थं ए बन्धो आगच्छतु, मम पुरतः उपविशतु, अनन्तरमेव भवन्तं दृष्ट्वा अहं ब्रह्मास्मि इति भविष्यति। कस्यापि आवश्यकता नास्ति। इत्युक्ते ध्यानस्य वर्गः गन्तव्यः, ट्रेनिंग सेंटर गन्तव्यं, तत्र गत्वा एव ध्यानं भवति, अन्यथा ध्यानं न शक्यते। ध्यानस्य कृते ध्वनिः इत्युक्ते म्यूजिक आवश्यकं, संगीतम् आवश्यकं, संगीतं विना ध्यानं न भविष्यति। अतः इदानीं ध्यानस्य पैकेज भवति, तत्र गत्वा आगच्छतु, अहं कुण्डलिनी जागरणं कारयिष्यामि, अथवा अहं ध्यानं पाठयामि, पश्यतु किं किं भवति, शिरसि चक्रं भ्रमति, तथा सर्वम्। अनन्तरं किं भवति, शरीरे पश्यतु, शरीरे औष्ण्यम् इदानीम् अनुभूयते, शैत्यम् अनुभूयते, सर्वेषां भवति। यथा यथा अस्माकं सूक्ष्मता अस्ति, देहस्य सर्वाः प्रतिक्रियाः अस्माभिः अवगन्तुं शक्यन्ते एव, तत्र सन्देहः कुतः। परन्तु पैकेज अस्ति इत्युक्ते तत्र किञ्चित् एकं सम्यक् लैट् म्यूजिक् स्थापितं भवति, आरोह अवरोह युक्तम्, अनन्तरं तत्र कश्चन एकः बोधयति, तदानीं वयं ध्यानं कुर्मः। एतत् सर्वं भवतु। प्राथमिक अवस्थायां किं करणीयं, मनसः किमपि आलम्बनम् इति कृतं, परन्तु ध्यानस्य कृते एतस् इत्युक्ते आत्मबोधस्य कृते एतत् सर्वं किमपि साधनं नापेक्षितम् एव। तत्र तु स्वरूपस्य वास्तविक ज्ञानमेव आवश्यकं भवति। अतः अहं स्वप्रभः, स्वप्रभः इत्युक्ते स्वप्रभोऽहम् इत्युक्ते नित्य शुद्ध बुद्ध मुक्त स्वभावोऽहम् इत्युक्ते नित्योऽहम्, शुद्धोऽहम्, बुद्धोऽहम्, मुक्तोऽहम्,
इति स्वस्य मम एषः स्वभावः इति। एवं द्वैतवर्जितः अहम्। द्वैतवर्जितः अहम्। इदानीम् उपविश्य यदा अहं ध्यानं करोमि मम देहस्य स्मरणं भवति खलु। देहे किंचित पीड़ा भवति चेदपि देहः स्मर्यते। यदा देहे किंचित पीड़ा भवति देहः स्मर्यते तदानीं अहं देहः द्वैतवर्जितः। इन्द्रियाणां विषयः भवति। किंचित ध्वनिः भवति अनुक्षणमेव कर्णयोः शक्तिः ध्वनिं ग्रहीतुं गच्छति। कश्चन आगतः इति कृत्वा नेत्रयोः उद्घाटनं भवति, कः आगतः इति। अतः एतेषां सर्वेषामपि नियन्त्रणार्थं तत्र बोधाय आवश्यकः किमस्ति। द्वैत सर्वं जगत् सम्पूर्णं द्वैतमेव अस्ति। अहं स्वयं कीदृशः अस्मि अद्वयः। अतः अद्वयोऽहम्। सर्वमपि सर्वैः सह सर्वपदार्थैः सह मम सम्बन्धः नास्ति, सद्गः नास्ति। इदानीं दृश्यमानः कश्चन पुरुषः स्त्री वा तस्य देहः सर्वं जगत् रूपमेव अस्ति। वास्तविकं तस्य तदन्तरभूतं यदात्मा अस्ति तत्तु एकमेव अस्ति, तदहमेव अस्मि। इत्युक्ते सोनाली रूपेण यत् दृश्यते तदहमेव अस्मि। अत्र अहम् एवं प्रकारेण, तत्र अहम् एवं प्रकारेण। मम मयि एव सर्वे विकल्पाः, सर्वेऽपि देहाः, सर्वं कल्पितमस्ति। अन्ततो गत्वा वास्तविकतया तु ब्रह्म चैतन्यमात्रमेव तद् अहमेव अस्मि। अतः एवं यदा चिन्तयति तदा ये केऽपि मनसि ये विचाराः चित्तयः सर्वे आगच्छन्ति ते सर्वे तु साक्षित्वेन चिन्तनेन एव गताः। अन्ततः गत्वा अहं तेभ्यः पृथक् स्वरूपतः एवम् इति यदा चिन्तयति द्वैतवर्जितः अस्मि इति, तदा अयं समाधिः कः समाधिः उच्यते शब्दविद्धः। यतोहि शब्द साहाय्येन स्वरूपबोधः क्रियते। दृश्य साहाय्येन परम ब्रह्म चैतन्ये आत्मनि स्थितिः, शब्द साहाय्येन ब्रह्म चैतन्ये आत्मनि स्थितिः। अर्थात एकत्र दृश्यानां विषये विवेकः आसीत्, अपरत्र यः द्रष्टा अस्ति तस्मिन् विषये विवेकः अस्ति। एवं द्रष्टा विषय विवेकः एषः यत्र नेत्रे निमील्य स्थित्वा क्रियते सः अयं समाधिः सविकल्पकः एव, सविकल्पकः समाधि। परन्तु शब्दविद्धः कस्मिन् देशे हृद्देशे। अतः अयं द्वितीयः समाधिः। हृद्देशे शब्दविद्धः सविकल्पक समाधिः इति द्वितीयम्। हृदयदेशे शब्दविद्धः सविकल्पकः समाधिः। समाधिद्वयम् अभवत्। सविकल्पके सविकल्पकस्य भेदतः अत्र हृद्देशे बाह्यदेशे इति चिन्त्यते। तेषु हृद्देशे एकः दृश्यानुविद्ध सविकल्पक समाधि हृदय देशे, अपरः शब्दानुविद्ध सविकल्पक समाधि हृदय देशे इति समाधिद्वयम् अभवत्। एवम् इतोपि समाधि चतुष्टयं निर्दिश्यते, तदनन्तरं पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।
प्रणमामि स्वामिन्। धन्यवादः स्वामिन्। धन्यवादः। प्रणमामि स्वामिन्। स्वामीजी। प्रणमामि स्वामिन्। आह्वयति अनन्तरमेव विषयः समाप्तः भवति। मनसि किमपि चिन्तनं प्रचलति, पुरतः आगत्य तदा घण्टातः कदाचित् अर्धघण्टातः तदेव चिन्तयति, अथवा पञ्चनिमेषेभ्यः आरभ्य 10 निमेषेभ्यः आरभ्य तदेव चिन्तयति। पुरतः कश्चन आगत्य यदा किमपि पृच्छति अनन्तरमेव एवं भवति, सः विषयः गच्छति स्म। तथापि मनः तत्र गतम् आसीत् इति बोधः न आसीत्। इदानीं मनः नास्ति, एवम् अटति गच्छति इति बोधः भवति खलु। प्रोग्रेस्, तदेव अस्ति प्रोग्रेस्। पूर्वं न ज्ञायते स्म, इदानीं ज्ञायते। इदानीम् इतोपि प्रयत्नं कुर्मः निरन्तरं, तदा मनः कुत्र गच्छति, अनन्तरं कियत् कालं तिष्ठति, तस्य बोधः भविष्यति। मनः गतम् इति चेत् आगच्छतु, पुनः पुनः मनः आगमिष्यति। एवं मनसः नियन्त्रणम्। एकं वारं वारम् उक्तं, मनः कुत्र गच्छति इति सम्यक् परीक्षणं करोतु। यत्र गच्छति सः विषयः तस्य सम्यक् विवेचनं करोतु, विवेकं तस्मिन् विमर्शं करोतु। वृथा एव अस्ति इति बोधः भवति। एकवारं द्विवारं त्रिवारं वृथा अस्ति रे, वृथा अस्ति रे, वृथा अस्ति रे, मनः अपि चिन्तयति अरे वृथा अस्ति रे। मनः तत्र न गमिष्यति, परन्तु अन्यत्र गमिष्यति। यदा अन्यत्र गच्छति तत्रापि पुनः तदेव चिन्तयतु। गतम् इति बोधः अस्ति चेत् वृथा रे करोति। अनन्तरं मनः चिन्तयति कुत्रापि गच्छामः वृथा एव अस्ति इति वदति चेत् मास्तु, अन्ततो गत्वा किमपि उत्कृष्टं चिन्तयति। एवम् अन्ततो गत्वा उत्कृष्टं प्राप्नोति आत्मस्वरूपम्। यदा आत्मस्वरूपतः अपेक्षया अन्यत् किमपि उत्कृष्टं नास्ति इति मनसि यदा भवति, तदा मनः अन्यत्र तिष्ठति, तदा मनः अत्रैव तिष्ठति। अतः मनसा एव इदमाप्तव्यम्। एवं सुसंस्कृतेन संस्कारयुक्तेन मनसा अयं प्राप्यते, इत्युक्ते अयमहं प्राप्यते इत्यर्थः। तदा भवति प्रयासः अस्ति। अतः भगवद्गीतायां भगवता उक्तं खलु, व्यासेन एवं वा? व्यासेन तु अस्ति, परन्तु किम् उच्यते, यदा स्वरूपतः जनाः मां कदा अवगच्छन्ति? बहवः जनाः एतस्मिन् मार्गे आगच्छन्ति भवन्ति, तेषु केचन एव मां स्वरूपतः अवगच्छन्ति। सहस्राधिकाः जनाः, कोटिशः जनाः भवन्ति, तेषु कश्चन एकः मां स्वरूपतः अवबुध्यते। इत्युक्ते कति जन्मानि गच्छन्ति, तदा एवं संस्कारः भवति मनसः, तदा एषा स्थितिः भवति। अतः सरलं कार्यं तु नास्ति, परं न शक्यते इत्यपि नास्ति। अतः उक्तं खलु, क्षुरस्य धारा निश्चिता दुरत्यया, उक्तं खलु। अस्तु, परन्तु इदानीं यदा ज्ञायते, मनः गच्छति इति ज्ञायते खलु, प्रगतिः अस्ति। इदानीं गच्छति चेत् तस्य इति ज्ञातं चेत्, पूर्वं दिनानि गच्छन्ति स्म, ज्ञातं न भवति स्म, इदानीं घण्टाभ्यन्तरेपि ज्ञायते चेत् बहु प्रगतिः अस्ति। क्षणाभ्यन्तरे ज्ञायते। अतः मनः यदा गच्छति तदा प्रति आनयामः। तदेव निग्रहः अस्ति। भगवतः कृपा, गुरुकृपया वयं यतामहे। आत्मकृपापि स्वयमपि वयं प्रयत्नं कुर्मः। धन्यवादः। तर्हि धन्यवादः।